नमस्कारः मित्राणि, मम नाम सुनीता शर्मा। अहं राष्ट्रीयसंस्कृतविश्वविद्यालये तिरुपतौ शास्त्रीयशिक्षाशास्त्री तृतीयवर्षं पठन्ती अस्मि। पराक्रमी अर्जुनः। अर्जुनः महाभारतस्य प्रमुखः नायकः प्रसिद्धश्च आसीत्। सः पञ्चपाण्डवेषु तृतीयः आसीत्। कुन्त्याः पुत्रः अर्जुनः इन्द्रदेवात् जातः। अर्जुनः द्रोणाचार्यस्य शिष्यः आसीत् तथा सः सर्वविधविद्यासु विशेषं कौशलं प्राप्तवान्। धनुर्विद्यायां तस्य निपुणता आसीत्। श्रीकृष्णेन सह तस्य गाढं मैत्रम् आसीत्। युद्धकाले श्रीकृष्णः तस्य सारथिः अभवत्। कुरुक्षेत्रयुद्धे अर्जुनः स्वबान्धवैः सह युद्धं कर्तुं सङ्कुचितः आसीत्। तदा श्रीकृष्णः तस्मै भगवद्गीताम् उपदिष्टवान्। तत्र अर्जुनः धर्मस्य, कर्मस्य, भक्तेः च मार्गं ज्ञातवान्। अर्जुनः वीरत्वस्य, अनुशासनस्य, सत्यनिष्ठायाः च प्रतीकः आसीत्। धन्यवादाः।